श्रीकालाक्षीमाहात्म्यं प्रथमोऽध्यायः 156 श्लोकम्। परस्परं सल्लबन्धशं पोषक्रूपरामुतं ततो मुनीश्वरा सर्वे नारदं मुनिपुङ्गवं कौतूहलसमायुक्ता बभ्रच्चुर्ब्रह्मणः सुतं भगवन् शृणुते वर्षे तपसा दूतकल्मष भुवनेषु च सर्वेषु ब्रह्माण्डान्तर्गतेषु च बहिष्ठेषु च सर्वेषु शरदस्तभशो बलात् निरोधो नास्ति भवत सर्वं त्वं वेत्सि तत्त्वतः तेषु सर्वेषु लोकेषु यानि क्षेत्राणि सन्दितो तेषां मध्ये विशिष्टं य क्षेत्रं शम्भो चिरन्दनं वयं तच्छ्रोतुमिच्छामः तस्माद्वं वक्तुमर्हसि। श्रीनारदः पुरा सनत्कुमारेण सर्वज्ञेन महात्मना कथितं क्षेत्रमाहात्म्यं वेदव्यासाय धीमते स एव सर्वं युष्माकं वक्तुमर्हति शब्दमाः इत्युक्ते नारदेनाद मुदा सर्वे मुनीश्वराः समीपस्थं महाभागं प्राहु सत्यवतीषुतं मुनेः भगवन् सर्वधर्मज्ञ वेदव्यासमहामुने विदूषां शम्भुभक्तानाम् अग्रकन्यस्त्वमेव हि पुराणानि च सर्वाणि वेदाशाङ्गान् महामते इतिहासान् भारतादीन् काव्यानि विविधानि च अलङ्कारां च विविधा नाटकान्यद्भुतानि च प्रकेलिका च विविधा शव्यङ्ग्या सरसास्तथा ज्ञातुं वक्तुं बोधयितुं तत्समो नास्ति भूतले तस्मात् क्षेत्रेषु सर्वेषु चिरन्दनमनुत्तमं वक्तुमर्हसि तत्क्षेत्रं भक्तानामनुकम्पया इति श्रुत्वा वशस्तेषां वेदव्यासो महामुनिः मुदा परमया युक्त प्राग सर्वान् मुनीश्वरान्। श्रीवेदव्यासः शृणुध्वं ऋषयः सर्वे युष्माकं यदमुत्तमम् अगस्त्य शम्भुभक्तानाम् अग्रगण्य पुरातनः सर्वज्ञाशूनो षट् वक्त्रा सर्वज्ञात वेदनः पुरा कैलासशिखरे शम्भुं नन्तुं समागताः इन्द्रादयो लोकबाला ब्रह्मविष्णो समन्विताः तदा भारेण मगता भूमिश्च विनिदोतरा दक्षिणा चोन्नतिं प्राप्ता सर्वलोकभयावका तदा विदा समन्वीक्ष्य दरिद्रीं च महेश्वरः स्वभक्तानाम् अग्रगण्यं तपोयोगसमन्वितम् अगस्त्यं चोदयामास स्थातुं मलयपर्वते शिवाज्ञां शिरसा धृत्वा कुम्भयोनिस्तदा अगरोत् तदा प्रभृति भूमिश्च सुषमा समवस्थिता तस्मात् स एव मुख्यश्च भक्तानां विदुषामपि युष्माकमतुलं प्रश्नं श्रद्धया वक्षति द्विजाः इति व्यासवशः श्रुत्वा मुनीन्द्रा प्रीतिसंयुताः पुरो अगस्त्यं समालोक्य जडाबन्धविराजितं शिवध्यानरतं शान्तं वेदशास्त्रविशारदं रुद्राक्षमालाभरणं भस्मोदुल्लितविग्रहं सुप्रसन्नमुखाम्बोजं स्वभासासूयसन्निभं प्रणम्य मुनयः सर्वे दुष्टुवोपरयामुधा जयत्वं भगवान् स्कन्द प्रसादादाब्धवेदन जयत्वं भगवान् स्कन्द चरणाशक्तमानस जयत्वं स्कन्दभक्तानाम् अग्रगण्य पुरातन जयत्वं सर्ववेदान्त पद्माकरदिवाकर स्कन्दविज्ञानदीपस्य वर्धीभूत जयप्रभो एवं श्रुत्वा महात्मानं पुनः प्रागूच तं मुने मकर्षे कुम्भयोने त्वं सत्यमीश्वरसन्निभः सुषमाशीद्यत पृथ्वी गयामलयवासिना आचम्य चतुरश्चिन्दोत्यस्ताधानं विमुक्तवान् विन्ध्यस्य संस्तम्भयिता चन्द्रादित्यविरोधिनः समस्तलोकभयदवधा बील्बलभक्षक धाम्रवर्णी जले नित्यं विधाय स्नानमुत्तमं भस्मस्नानं ततः कृत्वा नित्यकृत्यं विधाय च षोडशेनोपचारेण शिवलिङ्गार्चनं यदा त्रिकालं नियमेनैव करोषीश्वरपूजनं गया यद्गर्भितं शुद्धं जलं ब्रह्मकनैवृतम्।